अम्बरीषचरितं वैवस्वताख्यमनुपुत्रनभागजातनाभागनामक नरेन्द्रसुतोऽम्बरीषः सप्तार्णवावृतमखीदयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमनाः सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव न चिरादभृताः प्रसादम् येनास्य याचनमृतेऽप्यभिरक्षणार्थं चक्रं भवान् प्रविततारसहस्रधारम् सद्वादशीव्रतमतो भवदर्चनार्थं वर्षं ददौ मधुवने यमुनोपकुण्ठे पत्न्या समं सुमनसा महतीं वितन्वन् पूजां द्विजेषु विसृजन् पशुषष्टिकोटिं तत्राथ पारणदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तुं वृतश्च स नृपेण परार्तिशीलो मन्दं जगाम यमुनां नियमान् विधास्यन् राज्ञातपारणमुहूर्तसमाप्तिकेदाद् वारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तदत दिव्यदिशा विजानन् क्षिप्यन् कृतो धृतजटो कृत्यां च तामसिधरां भुवनं दहन्तीमग्रे विवीक्ष्य नृपतिर्न पदाश्च कम्पे त्वद्भक्तपादमभिवीक्ष्य सुदर्शनं ते कृत्यानलं शलभयन् मुनिवन्वदावीत् धावन् अशेषभुवनेषु भियास पश्यन्ने विश्वत्र चक्रमपि ते गतवान् विरिञ्चं कः कालचक्रमतिलङ्घ्यतीत्यपास्तः शर्वं ययौ स च भवन्तमवन्दतैव भूयो भवन्निलयमेत्य मुनिं नमन्तं प्रोचे भवानहमृषे ननु भक्तदासः ज्ञानं तपश्च विनयान्वितमेव मान्यं याह्यम्बरीषपदमेव भजेति भूमन् तावत् समेत्य मुनिना स गृहीतपादो राजापसृत्य भवदस्त्रमसावनौषीत् चक्रे गते मुनिरदाद किलाशिषोऽस्मै त्वद्भक्तिमागसि कृतेऽपि कृपां च शंसन्ने राजा प्रतीक्ष्य मुनिमेकसमामनाश्वान् सम्भोज्य साधु तमृषिं विसृजन् प्रसन्नं भुक्त्वा स्वयं त्वयि ततोऽपि दृढं रतोऽभूत् सायुज्यमाप च समां पवनेश पायाः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द आनन्दचिन्मयने शरणं श्रीचोट्टानिकर भगवती अम्मये शरणं नारायण अखिलगुरो भगवन् नमस्ते।